कुण्डलि कुमारि कुटिले चण्डि चराचर सवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षि। अभिधाकृतिर्भिधाकृतिः अचिदाकृतिरभिचिताकृतेर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वं। शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विभिन्नं भवनम् अमित्रं मित्रं लोष्टं च युवति बिम्बोष्टं कामपरिपन्थि कामिनी कामेश्वरि कामपीठमध्यगते कामदुग्धा भव कमले कामकले कामकोटि कामाक्षि। मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षिम्। अधिकाञ्चिकेळिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ति निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नाथ परिणता तरुणी शम्बालताशवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम्। अनुमितकुचकाठिन्याम् अधिवक्षपीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधशिरम्। ऐक्षिषिपाशाङ्कुशधर अस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चि निगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गिम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रये विद्यां मूकोऽपि जडिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवतीं एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी। पञ्चदशवर्णरूपं कञ्चन काञ्ची विहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्ब्ये परिणतिमतीं चतुर्धा पदवीं सुधीयां समेद्य सौषुम्नीं पञ्चाशदर्णकल्पित पदशिल्पां त्वां नमामि कामाक्षि। आधीक्षन्मम गुरुराटे आदीक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां निदिष्टामेव कामपीठगताम्।